आरम्भं कुर्मः। मेघदूतं यदि पश्यामः चेत् मेघदूतस्य रचनाकारः भवति अथवा रचनाकारः भवति अथवा तस्य रचयिता भवति महाकवि कालिदासः इति। इत्युक्ते महाकविभासस्य अनन्तरं यदि संस्कृतसाहित्यक्षेत्रे यदि कस्यचित् नाम आगच्छति तर्हि सः भवति एव कालिदासः इति। सदारम्भे एव किं भवति, भासस्य 13 नाटकानि प्रसिद्धानि भवन्ति, तदनु कालिदासस्य एव समयः आगच्छति एव। यदि पश्यामः चेत् तद् मेघदूतं कीदृशं काव्यं, तद् मेघदूतं भवति खण्डकाव्यम् अथवा गीतिकाव्यं। गतदिने वयम् अभिज्ञानशाकुन्तलविषये चर्चां कृतवन्तः, यथा तत्रापि वयं ज्ञातवन्तः तत् किम् आसीत् अभिज्ञानशाकुन्तलं, तदेकं नाटकमासीत्। तद्वदेव एतत् किं भवति, एकं खण्डकाव्यम् अथवा गीतिकाव्यं भवति। गीतिकाव्यम् इति शब्दस्य अर्थं भवति यद् गानं कर्तुं शक्नुमः तद् भवति गीति इति। अर्थात् यद् वयं गानं कर्तुं शक्नुमः तद् गीतिकाव्यम् इति वक्तुं शक्नुमः। यथा जयदेवस्य किम् अस्ति, गीतगोविन्द इति अस्ति, तदपि वयं गानं कर्तुं शक्नुमः एव। एतद् यदि पश्यामः चेत् एतत् भागद्वयं भवति। एकं भवति पूर्वमेघः, अपरमेकं भवति उत्तरमेघः इति। इत्युक्ते एतस्य भागद्वयं पूर्वमेघः पुनश्च उत्तरमेघः इति। अत्र प्रधानरसः भवति विप्रलम्भशृङ्गारः इति। अत्र छन्दं यदि पश्यामः चेत् छन्दः भवति मन्दाक्रान्तछन्दः। मन्दाक्रान्तछन्दस्य नियमः एवं भवति, अत्र 17 वर्णाः भवन्ति। यथा चतुर्थे वर्णे विरामः भवति, षष्ठवर्णे विरामः भवति, पुनश्च अन्तिमवर्णे विरामः भवति। एवं प्रकारेण अत्र 17 अक्षराणि सन्ति अथवा अक्षराणि सन्ति इति वक्तुं शक्नुमः। 17 वर्णाः भवन्ति एव मन्दक्रान्तछन्दसि एव। चतुर्थ षष्ठ अनन्तरमेव अन्तिमवर्णे एव तत्र विरामः भवति एव। अग्रे वदति मेघदूतं कीदृशरीतेः कविः नाम काव्यमासीत् इत्युक्ते वैदर्भीरीतेः एव काव्यमासीत्। एतत् यदि मेघदूतं वयं पश्यामः, वास्तविकरूपेण मेघदूतमपि किम् अस्ति न ब्रह्मवैवर्तपुराणं ततः पुनश्च वाल्मीकिरामायणतः एव गृहीतं भवति इति बहूनां मतं भवति। यथा वाल्मीकिरामायणे हनुमान् किं करोति, दूतरूपेण गच्छति सीतायाः अन्वेषणं कर्तुं, तद्वदेव स ततः किञ्चित् ज्ञानं प्राप्नोति। इत्युक्ते वास्तविकरूपेण किं भवति, कालिदासः यदा मेघदूतस्य रचनां करोति तस्मिन् समये सः प्रारम्भे किं करोति न वाल्मीकिरामायणं पठति, वाल्मीकिरामायणे यथा दूतरूपेण हनुमानस्य गमनं भवति तद्वदेव दूतरूपेण स मेघं प्रेषयितुम् इच्छति एव। पुनश्च अत्र ये पात्राणि सन्ति तेषां नाम इत्यादि विषये कुतः सङ्गृहीतम् इत्युक्ते ब्रह्मवैवर्तपुराणात् एव सङ्गृहीतम् अस्ति एव। अत्र नायकः यः अस्ति सः भवति यक्ष इति, तस्य नाम अस्ति हेमामाली इति। बहूनाम् अत्र सन्देहः भवति, सम्पूर्णे मेघदूते तु न उल्लिखितः अस्ति, किन्तु यदि वयं ब्रह्मवैवर्तपुराणं पश्यामः तत्र एतत् विषये एव उल्लेखः भवति एव। पुनश्च यक्षिणी या अस्ति सा तस्य नाम अस्ति विशालाक्षी इति। एतदपि ब्रह्मवैवर्तपुराणात् एव सङ्गृहीतं भवति एव। एकवारं संक्षेपेण सारांशेण वदामि, मेघदूतम् एकं खण्डकाव्यम् अथवा गीतिकाव्यं भवति। मेघदूतस्य भागद्वयं भवति, एकं पूर्वमेघः अपरमेकम् उत्तरमेघः। विप्रलम्भशृङ्गारस्य प्रयुक्तः भवति, मन्दाक्रान्तछन्दस्य प्रयुक्तः भवति, वैदर्भीरीति कविः अस्ति अथवा मेघदूतं वैदर्भीरीति मध्ये अस्ति। उपजीव्यमस्ति ब्रह्मवैवर्तपुराणं पुनश्च वाल्मीकिरामायणम् इति। यक्षस्य नाम अस्ति एव हेमामाली, पुनश्च यक्षिण्याः नाम भवति विशालाक्षी इति। अग्रे पश्यामः। यदि सम्पूर्णं कथं यदि वयं पश्यामः, दूतरूपेण सः किं करोति, यक्षस्य विरहगाथम् अत्र वर्णनम् अस्ति। यदि अत्र मूलरूपेण किम् अस्ति इति पश्यामः चेत् अत्र यक्षस्य विरहगाथा अत्र वर्णनं भवति एव। मेघदूतस्य उपरि एव किं भवति, मेघदूतसन्दर्भे प्रायः 50 अधिक टीका एव लिखिताः सन्ति एव। जर्मन् विद्वान् मैक्स् मुल्लर् एव सदारम्भे एव किं तत् जर्मन् भाषया एव किं तस्य करोति, जर्मन् भाषया पद्यानुवादं करोति। पुनश्च यः स्वेट्स् महोदय अस्ति सः जर्मन् भाषायां गद्यानुवादं करोति। तत् स्मरणे स्थापनीयं, मैक्स् मुल्लर् एव एतस्य पद्यानुवादः, पुनश्च स्वेट्स् महोदय जर्मन् भाषया एतस्य गद्यानुवादं करोति। अग्रे इतोपि किं वदति, एतस्य अङ्ग्रेजी अनुवादं यदि पश्यामः चेत् आर्थर् रैट् पुनश्च ए.जी. रुक् एते महोदयद्वयमेव एतस्य अङ्ग्रेजी अनुवादं कुर्वन्ति पद्यानुगुणमेव। हिन्दीभाषा एतस्य प्रायः 6 अनुवादः भवति, ओडियाभाषा एतस्य अनुवादद्वयमेव भवति एव। किं तस्य नाम विस्मरामि, तद् राधानाथ किमपि अस्ति, राधानाथ राय तु नास्ति, अपरः एकः जनः अस्ति, स एतस्य पद्यानुवादं सम्पूर्णरूपेण कृतवान् एव। खेमेन्द्रः कालिदासस्य मन्दाक्रान्तछन्दस्य एव प्रशंसां करोति। तदर्थमपि एकं वाक्यमपि सः अत्र लिखति, सुबुसा कालिदासस्य मन्दाक्रान्ता विराजते। अत्र कुत्र लिखितमस्ति इत्युक्ते खेमेन्द्रस्य सुब्रततिलक इति अस्ति, तत्रैव एतद् उल्लेखः भवति, सुबुसा कालिदासस्य मन्दाक्रान्ता विराजते। अग्रे पश्यामः, मेघदूते यदि वयं पश्यामः चेत् अत्र मुख्यरूपेण केचन अलङ्काराः सन्ति, यथा उपमा अलङ्कार, उत्प्रेक्ष्य अलङ्कार, रूपक अलङ्कार इत्यादीनाम् अलङ्काराणाम् अत्र सम्यक् प्रयुक्तः भवति। किन्तु यदि छन्दं पश्यामः चेत् एकः एव छन्दः अस्ति, सः छन्दः भवति मन्दाक्रान्तछन्दः इति।
डॉक्टर कीथ महोदय मेघदूतं किं करोति शोकगीतम् इति एकं वदति एव एतदपि स्मरणे स्थापनीयं तद् मेघदूतं डॉक्टर कीथ महोदय मेघदूतं किं वदति इत्युक्ते शोकगीतम् इति वदति इतोपि यदि पश्यामः चेत् मेघदूते वयं शोक अथवा करुण इत्यादीनां तु पश्यामेव अत्र विरहविच्छेदस्य भवति पुनश्च विप्रलम्भस्य अपि गीतं भवति एतदपि वक्तुं शक्नुमः एव अतः अत्र विप्रलम्भशृङ्गारस्य प्रयुक्तः भवति इति बहूनां मतम् अस्ति एव अत्र प्रमुखपात्राणि यदि पश्यन्ति चेत् यक्षः भवति यस्य नाम अस्ति हेमामाली यक्षिणी अस्ति विशालाक्षी मेघः अस्ति यः मेघः एव भवति पुनश्च कुबेरः अस्ति यः यक्षाधिपतिः भवति एव एते अत्रैव मुख्यपात्राणि सन्ति अन्ये सामान्यरूपेण स्थानानि ये सन्ति विहङ्गाः सन्ति एते सर्वे अत्र तथा एतेषां विषये उल्लेखः नास्ति प्रमुखरूपेण यक्ष पुनश्च मेघ एतयोः विषये अत्र वर्णनं भवति एव अग्रे अस्ति पश्यामः संस्कृतगीतिकाव्यानाम् आदिग्रन्थकारः भवति महाकवि कालिदासः इतः पूर्वं गीतिकाव्यानां रचना न आसीत् एव अग्रे अपि अस्ति दक्षिणवर्तनात् पुनश्च मल्लिनाथ मेघदूत लेखितुम् एव किं रामायणतः प्रेरणां प्राप्तवन्तः इति मतम् अस्ति एव अग्रे पश्यन्तु इतोपि यक्षः अलकाधीश्वर कुबेर तः एव श्रापं प्राप्य एव तद् रामगिरिपर्वते निवसति कदाचित् प्रश्नः भवितुमर्हति यक्षाय कः श्रापं ददाति इत्युक्ते अलकाधीशपुरी कुबेरः इति तत्र उत्तरं भवति एव अलकाधीशपुरी कः इत्युक्ते कुबेरः भवति एतदपि स्मरणे स्थापनीयमेव पुनश्च एतस्मिन् विषये कुत्र उल्लेखः इत्युक्ते पद्मपुराणे इति अपि स्पष्टं भवति एव इतोपि किञ्चित् पश्यामः तत्र इतोपि वदति तत्र योगिनी नामक आषाढकृष्ण एकादशी महात्मा प्रसङ्गः अस्ति ततः एव एषः प्रसङ्गः गृहीतम् इति मतं भवति एव ब्रह्मवैवर्तपुराणमपि मेघदूतस्य एव उपजीव्यम् इति स्पष्टं भवति पद्मपुराणापेक्षया एव ब्रह्मवैवर्तपुराणं मेघदूतस्य उपजीव्यम् इति बहूनां मतं भवति एतत् स्मरणे स्थापयन्तु मेघदूतस्य उपजीव्यं कः इत्युक्ते ब्रह्मवैवर्तपुराणम् इति मेघदूते यदि पश्यामः चेत् श्लोकसङ्ख्या भवति एतत्तु एकं पद्यमेव अस्ति अत्र गद्यस्य प्रश्ने एव न आगच्छति अत्र श्लोकसङ्ख्या भवति 15+100 इति तदपि भागद्वयं भवति एकं पूर्वमेघः अपरमेकमस्ति उत्तरमेघः इति पूर्वमेघे नाम तत्र श्लोकसङ्ख्या अस्ति 63 पुनश्च उत्तरमेघे श्लोकसङ्ख्या भवति 52 आहत्य संख्या भवति एव 15+100 इति यदि मल्लिनाथं यदि वयं पश्यामः मल्लिनाथः किं करोति 1+100 पद्यानामेव अनुवादं करोति अनेन किं ज्ञायते 6 श्लोकाः सन्ति निक्षिप्तः श्लोकः प्रक्षिप्तश्लोकसङ्ख्या भवति 6 इति अतः कदाचित् प्रश्नः आगच्छति मेघदूते प्रक्षिप्तश्लोकानां संख्या का इति तत्र भवन्तः वक्तुम् अर्हन्ति एव तत्र श्लोकसङ्ख्या भवति 6 इति परवर्ति प्रश्नं पश्यामः परवर्ति क्षम्यताम् मेघदूतस्य मुख्यरसं यदि पश्यामः चेत् तद् मुख्यरसः भवति विप्रलङ्घशृङ्गारः इति एतदपि स्मरणे स्थापयन्तु अत्र मुख्यरसः कः भवति विप्रलङ्घशृङ्गारः इति तत्र मुख्यरसः भवति एव एत्र केचन विषयाः सन्ति यथा उपजीव्यम् अस्ति ब्रह्मवैवर्तपुराणं श्लोकसङ्ख्या 15+100 पूर्वमेघे 63 पुनश्च उत्तरमेघे 52 मल्लिनाथस्य यत् टीका अस्ति सञ्जीवनी टीका तत्र किमस्ति 6 श्लोकाः प्रक्षिप्ताः सन्ति अग्रे पश्यामः एव संपूर्ण मेघदूतं मन्दाक्रन्तछन्दसि एव रचितमस्ति अत्र किञ्चित् सर्वेषां स्पष्टता भवेत् एव यक्षाधिपतिः भवति कुबेरः सः कुबेरः यक्ष यदा स्वकीयकार्ये एव किं प्रमादं करोति तस्मिन् समये यक्षाय कुबेरः श्रापं ददाति अतः कदा ददाति इत्युक्ते कार्ये सम्यक् न कार्यं करोति अतः एव तस्मै श्रापं ददाति अग्रे इतोपि वदति यद्यपि कालिदासः किं भवति मेघदूतस्य नाम मेघदूते कुत्रचित् अपि यक्षस्य नाम हेमामाली अथवा यक्षिण्या नाम विशालाक्षी न वदति तथापि ब्रह्मवैवर्ते यदि पुराणं पश्यामः तेन स यदा एतं प्रसङ्गं योजयामः तदा एतत् स्पष्टं भवति एव पुनश्च किमर्थं कति वर्षयुक्तं विरहः आसीत् विच्छेदः आसीत् इत्युक्ते एकवर्षात्मकः एतदपि स्मरणे स्थापनीयं भवति यक्षः कति वर्षमेव यक्षिणीतः अथवा स्वपत्नीतः विच्छेदः भवति इत्युक्ते एकवर्षमेव विच्छेदः भवति एव अग्रे इतोपि वदति श्रापकारणात् एव नष्टमहिमा कस्य यदा तस्य नष्टं भवति महिमा इत्युक्ते शक्ति तस्य ज्ञानं सर्वं नष्टं भवति तदा सः कुत्र निवसति इत्युक्ते रामगिरिपर्वते यक्षस्य निवासस्थानम् आसीत् एकवर्षनिमित्तं रामगिरिपर्वते इति तस्य वास्तविकगृहमासीत् अलकापुरी किन्तु श्रापकारणात् तस्य निवासस्थानम् आसीत् रामगिरिपर्वते इति अग्रे पुनश्च पश्यामः मेघदूतस्य आरम्भे यदि वयं पश्यामः चेत् किं भवति अत्र सः स्वकीयशापस्य 8 मासः एतदपि सः वदति अग्रे यथा नीत्वा मासन् कनकवलय तत्र स्पष्टं भवति तत्र मासान् तत्र व्ययं भवति कति मासान् इत्युक्ते 8 मासान् तत्र व्ययं भवति इदानीं 4 मासाः सन्ति अवशिष्टाः 4 मासाः सन्ति तदेव अत्र वदति एव तस्य निवासस्थानम् आसीत् कुत्र इत्युक्ते रामगिरिविषये कुत्र उल्लेखः अस्ति इत्युक्ते प्रथमे श्लोके अस्ति एव रामगिरिपर्वतविषये अग्रे परवर्ति बिन्दुः पश्यामः
मेघदूतस्य यः नायकः अस्ति सः यक्षः सः धीरो ललितनायकः भवति। यक्षिणी अस्ति सा स्वकीया एवं पद्मिनी नायिका भवति एव। पुनश्च अग्रे मेघदूत यदि वयं पश्यामः चेत् प्रसाद पुनश्च माधुर्य एतयोः गुणयोः अधिकाधिकः प्रयुक्तः भवति। पुनश्च यदि यत्र रीतिं पश्यामः चेत् वैदर्भ्यरीतिः एव प्रयोगः भवति एव। मेघदूतम् इत्यत्र समासः किं भवति? मेघ एव दूत यस्मिन् तदेव किम् अस्ति मेघदूतम् इति अस्ति। अर्थात् मेघ एव किं भवति? यत्र दूतरूपेण अस्ति तदेव काव्यं मेघदूतम् इति भवति। मेघ एव दूत यस्मिन् स एव मेघदूतम्। एवं प्रकारेण एतत् किं भवति? बहुव्रीहिसमासः भवति। कदाचित् प्रश्नः भवितुमर्हति मेघदूतं कः समासः इत्युक्ते बहुव्रीहिसमासः भवति एव। अग्रे पुनश्च भवति यक्षाणाम् अधिपति कुबेरस्य राजधानी कुत्र आसीत् इत्युक्ते अलगापुरी आसीत्। यक्षाणाम् अधिपति आसीत् कः इत्युक्ते कुबेरः, तस्य राजधानी कुत्र आसीत् इत्युक्ते अलगापुरी एव आसीत्। अलगापुर्यामेव यक्षस्य निवासस्थानमपि आसीत् एव। अलकापुरी कुत्र भवति इत्युक्ते हिमालयपर्वते कैलासनामकशिखरे एव तद् किं तद् अलकापुरी अस्ति इति एव तत्र स्पष्टं भवति। यदि वयं पश्यामः चेत् तत्र श्लोकाः सन्ति, तत्र श्लोके अपि तद् उल्लेखः भवति आकैलासात् विषकिशलय। श्लोकसङ्ख्यां किञ्चित् न स्मरामि, किन्तु तत्र एतेन किं ज्ञायते? आकैलासात् कैलासपर्यन्तं गमिष्यन्ति। के गमिष्यन्ति इत्युक्ते वलाकविहङ्गाः गमिष्यन्ति। क्षम्यतां, राजहंसः तत्र गमिष्यन्ति आकैलासपर्यन्तं। यतोहि ते मानोत्सुकाः, मानसरोवरं गन्तुम् इच्छुकाः सन्ति। अतः तेनैव ज्ञायते। तत्रैव पुनः वदति ते सहायः भविष्यन्ति इत्युक्ते मार्गे सहायः मेघस्य के भविष्यन्ति इत्युक्ते राजहंसः भविष्यन्ति। ते पर्वतपर्यन्तं गमिष्यन्ति। कैलासपर्वते मानसरोवरः अस्ति, तत्रैव अलकापुरी अस्ति इति तत्र स्पष्टं करोति। श्लोकसङ्ख्यां किञ्चित् न स्मरामि, किन्तु प्रथम 10 श्लोकमध्ये एव अस्ति। 10 इत्युक्ते तृतीय चतुर्थमपि त्यजतु एव, पञ्चमतः गच्छतु, तावत् अभ्यन्तरे अस्ति एव, किञ्चित् श्लोकसङ्ख्या न स्मरामि एव। रामगिरिपर्वत यदि विषये पश्यामः चेत् मल्लिनाथ पुनश्च बहूनां मतं यद् भवति तत् चित्रकूटपर्वतम् इति बहूनाम् एव मतं भवत्येव। अग्रे पुनश्च पश्यामः, प्रायः अत्र ये केपि बिन्दवः सन्ति ज्ञातवन्तः। अग्रे पश्यन्तु, पुनश्च अग्रवर्ति आषाढस्य प्रथमदिवसे यक्ष पर्वते एव यदा मेघमेव किं बप्पर्क्रीडा कर्तुम् एव मेघं स दृष्टवान् एव। बप्पर्क्रीडा इत्युक्ते गजः यथा किं क्रीडां करोति तद्वदेव स मेघमेव दृष्टवान् एव। कश्चित् पदं यदि वयं पश्यामः चेत् कश्चित् पदं ब्रह्मा इति शब्दस्य एव ज्ञानं भवति। तदर्थमेव कश्चित् इति शब्दः मङ्गलाचरणे मेघदूतस्य एव उल्लेखः अस्ति एव। कश्चित् कान्ता विरहगुणा स्वाधिकारात् प्रमत्तः। एवं प्रकारेण तद् मङ्गलाचरणस्य प्रथमा पङ्क्तिः भवति एव। मेघदूत यदि पश्यामः चेत् मेघदूतस्य मङ्गलाचरणं वस्तुनिर्देशात्मकमङ्गलाचरणम् अस्ति, अत्रापि न संशयः। पुनश्च अग्रे इतोपि अस्ति। यथा प्रथमश्लोके यदि वयं पश्यामः चेत् प्रथमश्लोके यक्षस्य श्रापविषये पुनश्च तत्रैव तस्य रामगिरिपर्वतस्य विषये वर्णनं भवति। रामगिरिपर्वतस्य महत्त्वादिविषये तत्र प्रथमश्लोके वर्णनं भवति। तद्वदेव यदि वयं द्वितीयं श्लोकं पश्यामः चेत् द्वितीयश्लोके किं भवति? सः यक्षः कथं दुर्बलः अभवत्, दुर्बलताकारणात् तस्य हस्तात् स्वर्णनिर्मितः यत् कङ्कणमस्ति सः कथं पतति इति तस्मिन् विषये द्वितीयश्लोके उल्लेखः भवति एव। अग्रे पुनश्च स्वकीयं कुशलवार्ताम् एव सः प्रेषयितुम् एव मेघं किं करोति? एव पुष्पगुच्छेन तत्रैव पुष्पेण गुच्छेन एव किं करोति? तमेव निवेदनं करोति। तत्र यक्षस्य मेघाय प्रथमं शब्दं किम् आसीत् इति कदाचित् प्रश्नः भवितुम् अर्हति। यक्षस्य मेघाय प्रथमशब्दम् आसीत् स्वागतम् इति। कथं स्वागतं करोति इत्युक्ते पुष्पगुच्छेन। तत्रैव यानि प्रस्फुटितानि पुष्पाणि सन्ति तैः पुष्पैः एव सः किं करोति? यक्षस्य स्वागतं करोति एव। अग्रे इतोपि पश्यामः एव, पुष्पार्घ्यै एव तस्य स्वागतं करोति। कुत्र करोति इत्युक्ते कुटुचकुसुमैः इति कुटुचार्थ आश्रमस्य कुसुमैः एव करोति इति तत्र भवति एव। प्रश्नः एवमेव आगच्छति, केन करोति इत्युक्ते कुटुचकुसुमैः करोति इति। अग्रे पञ्चमश्लोके अस्ति मेघस्य निर्माणं कथं भवति इत्युक्ते तत्र श्लोकं किञ्चित् न स्मरामि, तद्भवति किं तत्र धूम्र अग्नि वायुसलिलः एवं किमपि तत्र श्लोकम् अस्ति, पञ्चमश्लोकः अस्ति, किञ्चित् न स्मरामि। भवन्तः अपि तत् श्लोकं द्रष्टुम् अर्हन्ति एव। धूम्र अग्नि इति तु नास्ति एव, तद् न स्मरामि श्लोकं किञ्चित्। पञ्चमश्लोकः भवन्तः पश्यन्तु, समीपे अपि पुस्तकमपि नास्ति, अतः अन्यथा दृष्ट्वा अपि वक्तुं न शक्नोमि। अतः पञ्चमश्लोके एव उल्लेखः भवति मेघस्य एव निर्माणं कथं भवति इति। स तस्मै एव तादृशमेघाय एव स किं करोति? स्वकीयं वार्तां वदति एव। अग्रे पश्यामः एव, इतोपि अस्ति मेघ कीदृशमेघ इति वदति। मेघस्य कृते तत्र पदद्वयम् अस्ति, पुष्कर आवर्तकानां वंश एव मेघस्य उत्पन्न इति। कदाचित् प्रश्नः भवति कीदृशमेघ इत्युक्ते पुष्कर आवर्तकयुक्तः मेघ इति। पुनश्च अग्रे भवति यक्षमेघाय
मेघस्य सविधे तादृशी एका शक्तिः आसीत् यया शक्तिद्वारा सः किं करोति, स्व इच्छानुसारम् आकृतिं धारयितुमपि अर्हति। पुनश्च सः अपि मेघः अपि इन्द्रस्य प्रमुखव्यक्तिः, इत्युक्ते इन्द्रस्य अत्यन्त निकटतरव्यक्तिः भवति तत्र वदति। इदानीम् एकमेकं श्लोकम् अहं वदामि, प्रतिश्लोके किं किं तत्र उल्लेखः अस्ति इति, प्रत्येकश्लोकस्य सारांशः किं भवति इति। इतोपि सः वदति तत्र एव सन्तप्तानां त्वमपि शरणम्, इत्युक्ते सन्तप्ताः ये सन्ति, दुःखितजनाः ये सन्ति, तेषां सः एकः एव शरणं भवति एव, सः कः इत्युक्ते मेघः इति। अतः मेघद्वारा एव सः किं करोति, हलकां प्रेषयितुमेव स्वकीयं सन्देशं प्रेषयितुम् इच्छति एव। इतोपि तत्रैव भवति, तत्र पञ्चदशश्लोकाभ्यन्तरे भवति अलकापुरी वर्णनं भवति। अलकापुरी कीदृशम् अस्ति इत्युक्ते बाह्यश्चन्द्र, स्मरामि न एव श्लोकान् एव, तत्र बाह्य इत्युक्ते तत्र बहिः यत् स्थानम् अस्ति तत् स्थानं कीदृशम् इत्युक्ते तत्र बाह्योद्यान हरसिरश्चन्द्र एवं किमपि अस्ति, न स्मरामि किञ्चित्, तद् भवन्तः तत् अभिज्ञ मेघदूतं द्रष्टुं शक्नुवन्ति श्लोकान्। अलकापुर्या बहिः एव किम् अस्ति, यथा शिवस्य उपरि चन्द्रस्य भवति, तद्वैव चन्द्रकिरणैः एव तद् स्थानं किं भवति, प्रज्वलितः भवति, अथवा उज्ज्वलः भवति इति तत्र वदति एव। तेन एव किं भवति, तत्र यानि यानि भवनानि सन्ति तानि भवनानि अपि धवलवर्णानि भवन्ति इति वदति एव। पुनश्च मेघस्य शुभचिह्नः इति किं वदति, न पवन अनुकूल वहति। पुनश्च द्वितीय भवति वामभागे तद् कः अस्ति एव, चातकः। चातकः पक्षी शब्दं करोति, पुनश्च पवन अनुकूल पवन अस्ति, पुनश्च चातकपक्षी वामभागे शब्दं करोति। अतः अयं कालः समुचितकालः इति स तत्र वदति। एतदपि कदाचित् प्रश्नः भवति एव, अनुकूलः कथम् इति, इत्युक्ते चातकः वामभागे नुदति चातकः इति तत्र वाक्यम् एकं भवति। गर्भधान उत्सवकालात् आकाशे एव तद् के भवन्ति, बगुलाः ये सन्ति ते पक्षयः विहङ्गाः अपि तत्र आकाशमार्गे गच्छन्ति एव। पुनश्च तावदेव अस्ति। अग्रे इतोपि पश्यन्तु, तत्र यक्षः मेघं यक्षिणीविषये भातृजायाम् इति सम्बोधनं करोति, एतदपि स्मरणे स्थापयन्तु। तद् 20तमे अथवा 20 अभ्यन्तरे एव सन्ति एते श्लोकाः। मानसरोवराय उत्सुकाः एव तत्र ये सन्ति, मानसरोवराय उत्सुकाः के सन्ति इत्युक्ते राजहंसाः। परवर्तिबिन्दु अत्र भवति, मानसरोवर आगच्छति चेत् मानसरोवर पदेन सह पदत्रयं नियुक्तः भवति। यथा एकमस्ति राजहंसः इति, द्वितीयं भवति अलकापुरी इति, क्षम्यतां कैलासपर्वतं। कैलासपर्वतस्य समीपे एव तत् किं भवति, मानसरोवर अस्ति। तो मानसरोवराय गन्तुम् एव राजहंसाः उद्यताः सन्ति, इच्छुकाः सन्ति। किमर्थं सन्ति इत्युक्ते मेघ आगमनकारणात् एव। ते मुखे किं धारयन्ति, न विषकिशलय, इत्युक्ते तद् मृणाल खण्डानि एव मुखेषु संस्थाप्य एव मेघेन सहित एव पर्वतपर्यन्तं ते मानसरोवराय गन्तुं वा मानसरोवराय गमिष्यन्ति एव। अग्रे अस्ति एव इतोपि वदति, श्री तत्र मेघदूतस्य रामगिरिपर्वते कस्य पादचिह्नः अस्ति इत्युक्ते श्रीरामचन्द्रस्य पादचिह्नः अस्ति एव। तत्रैव प्रणामं कृत्वा ततः विदायं स्वीकरोतु इति वदति एव। इतोपि वदति, सः तस्य गमनं कुतः भवेत् इत्युक्ते तस्य गमनं भवेत् तत्र रामगिरिपर्वतः उपरि गत्वा ततः उत्तरदिगे एव तत्र गन्तव्यम् इति सः तद् वदति एव। अग्रे पुनश्च वदति, दिगङ्गनाचार्य वसुबन्धुः शिष्यो एव आसीत्। पुनश्च अग्रे पुनश्च वदति, इन्द्रधनुयुक्तः श्यामलमेघं गोपवेशधारी भगवान् श्रीकृष्णेन सह एव तुलनां भवति। अत्र उपमा अलङ्कारस्य प्रयुक्तं भवति, तद् मन्ये 15तः एव 21 मध्ये स्यात् एव। तद् यद् इन्द्रधनुधारी श्यामलवर्णयुक्तः मेघः अस्ति, सः कीदृशमस्ति इत्युक्ते गोपवेशधारी श्रीकृष्णेन सह सम्बन्धितः भवति एव। मेघस्य यात्रामेव तत्र प्रारम्भिकसमये कः आगच्छति, मेघस्य प्रथमे आगच्छति एव मालप्रदेशः एव आगच्छति एव। पुनश्च ततः मालप्रदेशे सामान्यरूपेण वृष्टिं कृत्वा पुनश्च तत्र पश्चिमदिशां प्रति सामान्य गत्वा तत्र वृष्ट्यादिकं कृत्वा भूमिं सुगन्धितं कृत्वा पुनः उत्तरदिशामेव गमनाय सः निर्दिशति एव। इत्युक्ते प्रारम्भे सः तद् रामगिरिपर्वते एव रामस्य चरणेषु एव तद् वन्दनां कृत्वा स्नेहं कृत्वा अग्रे सः उपरि गच्छति, उपरितः सः उत्तरदिशां गच्छति। प्रारम्भिकसमये मालप्रदेशः आगच्छति, मालप्रदेशात् परं सः कुत्र गच्छति इत्युक्ते मालप्रदेशः सामान्य पश्चिमदिशां प्रति गच्छति, तत्र सामान्य वृष्टिं कृत्वा पुनश्च अग्रे आगत्य गच्छति कुत्र इत्युक्ते तत् उत्तरदिशां प्रति एव गच्छति। अग्रे सः किं भवति, तस्य अमरकूटपर्वतः आगच्छति। तत्र अमरकूटपर्वते यद् अग्निः प्रज्वलति तद् अग्निमेव सः तद् निर्वाय सः किं करोति, तत्रैव सामान्य स्थित्वा पुनश्च अग्रे गमिष्यति। अग्रे पुनश्च वदति, एवं मेघस्य प्रथमपर्वतः इति कदाचित् प्रश्नः भवति। मेघस्य प्रथमपर्वतः किमस्ति इत्युक्ते अमरकूटपर्वतः इति।
अग्रे पुनश्च वदति तद् 26-27 अयं प्रसङ्गः आगच्छति एव। आम्रकूटे ये आम्राणि सन्ति ते आम्राणि किं भवन्ति, अत्यन्तपक्व आम्राणि सन्ति एव, पक्वफलानि सन्ति। तत्र यदा मेघः गत्वा छायादितः भवति अथवा आच्छादितः भवति तस्मिन् समये तद् दर्शनीययोग्यः भवति। केषां कृते इत्युक्ते तद् देवानां कृते एव भवति एव, देवदम्पतीनां कृते दर्शनीयः भवति एव। अमरकूटपर्वते इतोपि अग्रे वदति सः, अमरकूटपर्वतस्य कुञ्जवनवासीनां कृते एव उपयुक्तः भवति अयं स्थानमेव। अग्रे पुनश्च भवति मेघदूतस्य प्रथमा नदी इत्युक्ते मेघस्य प्रथमा नदी भवति रेबा नदी, यस्य इदानीन्तन नाम भवति नर्मदा इति। यः खलु यद् नर्मदा अथवा रेबा नदी अस्ति, नद्याः तद् उद्गमस्थानं भवति विन्ध्यपर्वते इति। इत्युक्ते प्रथमप्रदेशमस्ति मालप्रदेशः, पर्वतः भवति आम्रकूटपर्वतः, प्रथमा नदी भवति रेबा नदी अथवा नर्मदा नदी, तस्य उद्गमस्थानं किमस्ति, विन्ध्यपर्वते इति भवति एव। अग्रे वदति यद् नर्मदा अथवा रेबा नद्याः जलं किम् अस्ति एव, हस्तीनाम् एव मदेन तद् किं भवति, सुगन्धितं भवति। पुनश्च तत्र नदीनां समीपे ये तटवर्ती वृक्षाः सन्ति तेषामेव, तत्र ये जामुवृक्षाः सन्ति तेषामेव किं भवति, काण्डद्वारा तद् जलं सुगन्धितं भवति, पुनश्च औषधियुक्तं भवति एव। यदर्थं सिद्धजनानां स्त्रीणां कृते किं भवति, तद् अत्यन्त आवश्यकं भवति, सर्वेषां कृते, केवलं तेषां कृते इति न। अग्रे इतोपि किं भवति, सिद्धजनाः स्त्रियः यदा मेघस्य कम्पनं शृण्वन्ति तदा ते भयविप्तं भवन्ति, प्रेमीणाम् एव आलिङ्गनं कुर्वन्ति इति स अग्रे वदति एव। किञ्चित् कष्टं भवति, सत्यं वदामि। यदा वयं मेघदूतं साक्षात् पाठयामः महाविद्यालयेषु अथवा अभिज्ञानशाकुन्तलं, तत्र कालिदासः यथा रसाणां प्रयोगं कृतवान्, यथा प्रसङ्गाणां स्थापनं कृतवान्, तत् किञ्चित् पाठने कष्टं भवति एव। केचन श्लोकाः तु सामान्याः भवन्ति, किन्तु केषुचित् श्लोकेषु एतावत् एव तस्य शृङ्गारस्य प्रयोगं भवति, तत् पाठने कदाचित् साक्षात् श्लोकस्य कष्टं भवति एव। अस्तु, अग्रे पश्यामः। रेबा नदीं यदा सः पारं करोति, नाम अग्रे गच्छति, तस्मिन् समये सः दशार्णम् इति स्थानं प्राप्नोति एव। दशार्णं स्थानं सः प्राप्नोति। तद् इदानीन्तन किं भवति, विदिशा इति भवति। दशार्ण इति इदानीं किं मध्यप्रदेशः अथवा छत्तीसगढ़ इति एव प्रसिद्धं भवति। दशार्णप्रदेशस्य राजधानी किम् आसीत् इत्युक्ते विदिशा इति आसीत्। कदाचित् प्रश्नः भवितुमर्हति एव, दशार्णप्रदेशस्य राजधानी कः आसीत् इत्युक्ते विदिशा इति। दशार्ण इति शब्दस्य अर्थं किं, दशदुर्गों का प्रदेश, दशदुर्गाणां प्रदेशः एव भवति दशार्णः इति। विदिशा प्रदेशे अथवा विदिशा तस्य राजधानी का नदी आसीत् इत्युक्ते वेत्रवती नदी आसीत्। एतदपि स्मरणे स्थापयन्तु। एतावत्पर्यन्तं वयं मालप्रदेशात् परम् आम्रकूटपर्वतात् परं वयं तद् अग्रे पुनश्च रेबा नदी अथवा तस्य अपरनाम अस्ति नर्मदा नदी इति। अग्रे पुनश्च तद् दशार्णप्रदेशः आगच्छति। दशार्णप्रदेशस्य राजधानी भवति एव विदिशा इति। विदिशाप्रदेशे एव तत्र एका नदी भवति, यस्य नाम अस्ति वेत्रवती इति। अग्रे वदति पुनश्च तत्र इतोपि किमस्ति, ये मुख्य अंशाः सन्ति तानेव अहमत्र संक्षेपेण एव स्थापयामि। विदिशा इति स्थाने तत्र निच्चैः इति एकं पर्वतम् अस्ति, तत्र सामान्यरूपेण सः तिष्ठति एव। अग्रे पुनश्च वदति मेघस्य मार्गे तद् उज्जयिनी एव, तद् अधिक अत्र उज्जयिनी अत्र अधिकरूपेण एव तद् वर्णनं भवति। मेघस्य मार्गं भवति, उज्जयिनी आगच्छति, तत्र सः सामान्यरूपेण तिष्ठति, पुनश्च अग्रे गमनाय सः सूचयति एव। उज्जयिनी मध्ये यदा सः तिष्ठति तदा सः महाकालस्य दर्शनं, तत्र स्नानम् इत्यादि विषये तत्र सूचयति एव। तद् उज्जयिनी मध्ये यदा सः गच्छति तत्र निर्विन्ध्य नामकं नदी अस्ति, तत्रापि किञ्चित् मेलनाय अपि सः सूचयति। अग्रे सः किं करोति, तद् उज्जयिनीतः अग्रे सः किं नदी आसीत्, अन्तिमा नदी आसीत् निर्विन्ध्या इति। निर्विन्ध्य नदीतः सः अग्रे किं करोति, निर्विन्ध्य नदीं पारं कृत्वा सः सिन्धुं नदीं प्रति गच्छति। तत्र सिन्धुनदी किं भवति, यदा सः मेघं प्राप्नोति तस्मिन् समये सः किञ्चित् दीर्घं भविष्यति, यतोहि सः सिन्धुनदी किम् अस्ति, मेघं त्यक्त्वा सा कृशा जाता। इदानीं मेघं प्राप्य सा किं तद् बृहत्काय भविष्यति एव। अग्रे पुनश्च किम् आगच्छति, अवन्ती इति स्थानम् आगच्छति। अवन्ती मध्ये वश्यराज उदयनः अस्य कथा सर्वे वृद्धजनाः जानन्ति इति वदति एव। पुनश्च अग्रे इतोपि वदति उज्जयिनी, तत्र उज्जयिनीमेव देदीप्यमान स्वर्ग इति अपि, अर्थात् स्वर्गस्य कश्चन अंशः इति वदनं तत्र वदन्ति। पुनश्च उज्जयिन्याः अपरनाम अपि विशाला इति अपि तत्र उल्लेखः भवति एव। अग्रे पुनश्च वदति किं, सिप्रा नदी विषये। सिप्रा नदी अग्रे आगच्छति। अग्रे वदति वायु किं करोति, सिप्रनद्याः तद् किम् अनुकूलं भवति, अतः सिप्रनदी अग्रे आगच्छति। पुनश्च उज्जयिनी यद् विपणिम् अस्ति तदपि अत्यन्तं विशालकायम् अस्ति इति तस्मिन् विषये वदति। पुनश्च महाराज प्रद्यूत, पुनश्च वासवदत्ता, यथा महाराज प्रद्यूतस्य पुत्री, क्षम्यतां, प्रद्यूतस्य पुत्रीं वासवदत्ताम् अपहरणं विषयं कः करोति, वासवदत्ताम् अपहरणं कः करोति इत्युक्ते उदयनः करोति।
वासवदत्ता कस्य पुत्री भवति इत्युक्ते प्रद्युतस्य पुत्री भवति। यम् उदयनः किं करोति तद् अपहरणं करोति। अग्रे इतोपि किञ्चित् अस्ति, प्रायः समाप्तेः सन्निकटं भवति। सम्पूर्णं मेघदूतं यतोहि वयं चर्चां कुर्मः अतः किञ्चित् बहुकालः आगच्छति एव। मेघ उज्जयिनी इति किं भवति, तत्र यद् छत्राणि भवन्ति तत्र सामान्यरूपेण रात्रिव्ययं कर्तुं स वदति। तदनन्तरं सः किं करोति, अग्रे पुनश्च गमनाय सूचयति एव। तत्र अग्रे पुनश्च गम्भीरा इति नदी आगच्छति। ज्ञातस्वादो बिभृतजघनां को विहातुं समर्थ इति तत्र प्रसिद्धं सूक्तिः अपि अस्ति गम्भीरनदीविषये। अग्रे पुनश्च भवति देवगिरिविषये। देवगिरी तत्र निवासिका अस्ति इत्युक्ते स्वामी कार्तिकेय भवति। देवगिरिपर्वते यः निवसति तस्य वाहनः भवति मयूरः। तमपि स्कन्दभगवान् अपि तत् कथ्यते एव। अग्रे अपि भवति, अग्रे महाराज रन्तिदेव यशरूप तत्र चर्मवती नदी भवति। तत् चर्मवती नदी इति आगच्छति। चर्मवती नदीं यदा सः पारं करोति अग्रे सः दशपुर इत्यस्य एव स्त्रीणाम् उच्छुकताविषये उल्लेखः भवति। पुनश्च दशपुरतः सः अग्रे गत्वा ब्रह्मवर्तप्रदेशमेव प्राप्नोति। यत् ब्रह्मवर्तप्रदेशं महाभारतस्य किं तद् युद्धभूमि कुरुक्षेत्रम् एव तद् दर्शयति। पुनश्च बलराम महाभारतात् युद्धे विमुखः भवति। तस्य पत्नी रेवत्याः किं चक्षुषा एव उपमा सरस्वती। तत्र पुनश्च लाङ्गळी इति शब्दः बलरामस्य कृते एव उल्लेखः भवति एव। किञ्चित् शीघ्रं समापयामः एव। सरस्वती नद्याः यद् जलं भवति तद् अत्यन्तं पवित्रं भवति, किन्तु तद् किं भवति, श्यामवर्णः भवति एव। अतः सः किं करोति, बलरामः तस्य जलमेव पीतवान्। अग्रे सः पुनश्च कुरुक्षेत्रम् इदानीं प्राप्नोति। कुरुक्षेत्रतः अग्रे एव कनखनलपर्वतः भवति, यत्र पार्वत्याः उपहासं कृत्वा गङ्गानदी वहति इति वदति एव। अग्रे गङ्गायाः कृते जह्नुकन्या इति अपि शब्दस्य अत्र प्रयुक्तं भवति एव। कनखनल हरिद्वारसमीपवर्ती एव तत्र स्थानं भवति। पुनश्च मेघम् एव तद् हरिद्वारम् इत्युक्ते प्रायः तद् हिमालयस्य समीपे एव अस्ति इति इदानीं दर्शयति एव। हिमालयं प्रति यदा सः गच्छति तत्र किं भवति, शिवः भवति। शिवः किं करोति नाम, यद् तत्र किं भवति, तत् कादुवं भवति, तं तादृशमेव शोभमेव प्राप्स्यति। अग्रे पुनश्च हिमालयपर्वते पुनश्च तत्र मेघः सरम्भाणां किं तद् दृष्ट्या एव तद् नष्टं भविष्यति। अग्रे पुनश्च हिमालयपर्वते शिवस्य चरणेषु एव सिद्धजनानां पूजां कुर्वन्ति, तेषामेव परिक्रमामपि कुर्वन्ति। हिमालयपर्वते मृदुङ्ग यथा शब्दं कृत्वा सः सङ्गीतपूर्णमपि तत्र परिवेशमपि करिष्यति। एतत् प्रायः पूर्वमेघस्य अन्तिमे चरणेषु वयमेव। तद् हिमालयस्य पर्वतविषये तत्रैव वदति। इतोपि कौचन्ध्य भगवान् परशुरामपि तस्य प्रणामं कृतवान् इति वदति। प्रायः एवं प्रकारेण हंसः अपि तेन सह ये आगताः आसन् राजहंसाः, ते अपि मानसरोवरं गमिष्यन्ति। पुनश्च तद् कौञ्चरन्ध्रं मार्गेण गत्वा सः राजा वलिं यथा भगवान् विष्णु एव पादं दर्शितवान्, तथैव सः अपि स्वकीयं किं करिष्यति, पादं दर्शयिष्यति अथवा तथैव प्रतीतं भविष्यति इति वदति। कौञ्चरन्ध्र इत्युक्ते तत्र अर्थं भवति हंसद्वारः इति, एतदपि किञ्चित् स्मरणे स्थापनीयं भवति। कौञ्चरन्ध्रं यदा सः नाम किं तत् पारं कृत्वा अग्रे गच्छति, तस्मिन् समये सः हिमालयस्य अतिथिः भवति। हिमालयस्य परिभ्रमणं कृत्वा सः पुनश्च पार्वत्याः कृते किं तद् सोपानस्य रूपेण एव कार्यं करिष्यति। कैलासपर्वते किं तद् अग्रे वदति, तत्र ये देवी स्त्रियः सन्ति तेषां कृते कङ्कणसदृशम् एव तेषां सहायतां करिष्यति। पुनश्च अन्तिमे सः तत्र हिमालयपर्वते यत्र अग्निः प्रज्वलितो भवति तदपि सः निर्वापयिष्यति। एवमेव अद्य आसीत् एव मेघदूतस्य संक्षिप्तविवरणम्। अग्रे वयम् इतोपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वद संस्कृतं, वन्दे मातरं। धन्यवादः। अग्रे मिलामः।